नमस्सर्वेभ्यः सुप्रभातं च। अद्य भारतीये नाट्यशास्त्रे अङ्गाभिनयः नाम नवमे अध्याये शरीर उरादीन कर्माणि शृणुमः। आभ्यग्नमथ निर्भुग्नं तथा चैव प्रकम्पितम् उद्वाहितं समं चैव ह्युरः पञ्चविधं स्मृतं निम्नमुन्नतपृष्ठं च व्याभुग्नां संश्लथं क्वचित् आभुग्नं तदुरोज्ञेयं कर्म चास्य निबोधत सम्भ्रम विषादमूर्च्छा शोकभयव्याधिहृदयशल्येषु कार्यं शीतस्पर्शे वर्षे लज्जान्वितीर्थवशात् स्तब्धं च निम्नपृष्ठं च निर्भुग्नां समुन्नतम् उरो निर्भुग्नमेतद्धि कर्म चास्य निबोधत स्तम्भे मानग्रहणे विस्मयदृष्टे च सत्यवचने च अहमिति च दर्पवचने गर्भोत्साहे च कर्तव्यम् ऊर्ध्वक्षेपैरुरो यत्र निरन्तरकृतैर्युतं प्रकम्पितं तु तज्ञेयमुरो नाट्यप्रयोक्तृभिः हसितरुदितेषु कार्यं श्रमे भये श्वासकाशयोश्चैव हिक्के दुःखे च तथा नाट्यज्ञैरर्थयोगेन उद्वाहितं तूर्ध्वकृतम् उरोज्ञेयं प्रयोक्तृभिः दीर्घोच्छ्वासोन्नतालोके जृम्भणादिषु चेष्यते सर्वैरेवाङ्गविन्यासै चतुरश्रकृतैः कृतम् उरसमं तु विज्ञेयं स्वस्थं सौष्ठवसंयुतम् एतदुक्तं मया सम्यक् उरसस्तु विकल्पनम् अतः परं प्रवक्ष्यामि पार्श्वयोरिह लक्षणम् नतं समुन्नतं चैव प्रसारितविवर्तिते तथापसृतमेवं तु पार्श्वयोः कर्म पञ्चथा कटी भवेत् तु व्याभुग्ना पार्श्वमाभुग्नमेव च तथैवोपसृतां च किञ्चित् पार्श्वं नतं भवेत् नतस्यैवापरं पार्श्वं विपरीतं तु युक्तितः कटी पार्श्वभुजांश्चाप्युन्नतैरुन्नतं भवेत् आयामनादुभयतः पार्श्वयोः स्यात् प्रसारितं परिवर्तात्रिकस्यापि विवर्तितमिहेष्यते विवर्तितापनयनात् भवेदपसृतं पुनः पार्श्वलक्षणमित्युक्तं विनियोगं निबोधत उपसर्पेण तं कार्यमुन्नतं चापसर्पणे प्रसारितं प्रहर्षादौ परिवृत्तौ विवर्तितं विनिवृत्ते त्वपसृतं पार्श्वमर्थवशात् भवेत् एतानि पार्श्वकर्माणि जठरस्य निबोधत क्षामं खल्लं च पूर्णं च सम्प्रोक्तम् उदरं तत्त्रिधा तनुक्षामं नतं खल्लं पूर्णमात्मादमुच्यते क्षामं हासे च रुदिते निःश्वासे जृम्भणे भवेत् व्याधिते तपसि श्रान्ते क्षुधार्ते खल्लमिष्यते पूर्णमुच्छ्वसिते स्थूले व्याधितादृशनादिषु इत्येतत् उदरस्योक्तं कर्म कट्या निबोधत छिन्ना चैव निवृत्ता च रेजिता कम्पिता तथा उद्वाहिता चेति कटी नाट्ये नृत्ये च पञ्चथा कटी मध्यस्य वलनात् छिन्ना संपरिकीर्तिता पराङ्मुखस्याभिमुखी निवृत्ता स्यान्निवर्तिता सर्वतो भ्रमणाच्चापि विज्ञेया रेचिता कटी तिर्यग्गता गता क्षिप्रं कटी ज्ञेया प्रकम्पिता नितम्बपार्श्वोद्वहनात् शरैरुद्वाहिता कटी पुनश्चासां प्रवक्ष्यामि विनियोगप्रयोजनं
छिन्नाव्यायामसम्भ्रान्तव्यावृत्तप्रेक्षणादिषु निवृत्तावर्तने चैव तेजिता भ्रमणादिषु कुब्जवामननीचानां गतो कार्या प्रकम्पिता स्थूलेषु द्वाहिता योज्या स्त्रीणां लीलागतेषु च कम्बनं वलनं चैव सम्भनोद्वर्तने तथा विवर्तनं च पञ्चैतान्यूरुकर्माणि कारयेत् नमनोन्नमनात् पार्ष्णेर्मुहुः स्यादूरुकम्बनं गच्छेदभ्यन्तरं जानु यत्र तद्वलनं स्मृतं स्तम्भनं चाभिविज्ञेयम् अपवृत्तक्रियात्मकं वलितावित्थकरणादुद्वर्तनमितीरितम् पार्ष्णिरभ्यन्तरं गच्छेत् यत्र तत्तु निवर्तनं गतिष्वथमपात्राणां भये चापि हि कम्बनं वलनं चैव कर्तव्यं स्त्रीणां स्वैरपरिक्रमे सात्वस्ये च विषादे च स्तम्भनं सम्प्रयोजयेत् व्यायामे ताण्डवे चैव कार्यमुद्वर्तनं बुधैः विवर्तनं च कर्तव्यं सम्भ्रमादिपरिक्रमे यथा दर्शनमन्यच्च लोकाग्राह्यं प्रयोक्तृभिः इत्युर्वोर्लक्षणं प्रोक्तं जङ्घयोश्च निबोधत आवर्तितं नतं क्षिप्तम् उद्वाहितमथापि वा परिवृत्तं तथा चैव जङ्घाकर्माणि पञ्चथा वामो दक्षिणपार्श्वेन दक्षिणश्चापि वामतः पादो यत्र व्रजेद् विप्रस्तदावर्तितमुच्यते जानुनः कुञ्जनाच्चैव नतं ज्ञेयं प्रयोक्तृभिः विक्षेपाच्चापि जङ्घाया क्षिप्तमित्यभिधीयते उद्वाहितं च विज्ञेयम् ऊर्ध्वमुद्वाहनादपि प्रदीपनयनं तत् यत्तु परिवृत्तं तदुच्यते आवर्तितं प्रयोक्तव्यं विदूषकपरिक्रमे नतं चापि हि कर्तव्यं स्थानासनगतादिषु क्षिप्तं व्यायामयोगेषु ताण्डवे च प्रयुज्यते तथा चोद्वाहितं कार्यं आवित्थगमनादिषु ताण्डवादौ प्रयोक्तव्यं परिवृत्तं प्रयोक्तृभिः इत्येवं जङ्घयोः कर्म पादयोस्तु निबोधत उद्घट्टितः समश्चैव तथाग्रदलसञ्जरः अञ्जितः कुञ्जितश्चैव पादः पञ्चविधः स्मृतः स्थित्वा पादतलाग्रेण पार्ष्णिर्भूमौ निपात्यते यस्य पादस्य करणे भवेदुत्खट्टितस्तु सः अयमुत्खट्टितकरणेष्वनुकरणार्थं प्रयोगमासाद्य द्रुतमध्यमप्रचारः सकृदसिक् असकृत्वा प्रयोक्तव्यः स्वभावरचितो भूमौ समस्थानश्च यो भवेत् समपादः स विज्ञेयः स्वभावाभिनयाश्रयः स्थिरस्वभावाभिनये नानाकरणसंश्रये चलितश्च पुनः कार्यो विधिज्ञै पादरेचिते उत्क्षिप्ता तु भवेत् पार्ष्णिः प्रसृतोऽङ्गुष्टकस्तथा अङ्गुल्यश्चाञ्चिता सर्वा पादे कृत्तलसञ्चरे रोदननिकुट्टने स्थित निशुम्भने भूमिताडनभ्रमणे विक्षेपविविधरेचकपार्ष्णिक्षतगमनमेतेन पार्ष्णिर्यस्य स्थिता भूमा ऊर्ध्वमग्रतलं तथा अङ्गुल्यश्चाञ्जिता सर्वा सपादोञ्जित उच्यते पादाग्रक्षतसञ्जारे वर्तिते तथा एष पादाहते कार्यो नानाभ्रमरकेषु च उत्क्षिप्ता यस्य पार्ष्णिः स्यादङ्गुल्यः कुञ्चितास्तथा तथा कुञ्चितमध्यश्च सपादः कुञ्चितः स्मृतः उपान्तगमने चैव वर्तितोद्वर्तिते तथा अधिक्रान्तक्रमे चैव पादमेतं प्रयोजयेत् उत्क्षिप्ता तु भवेत् पार्ष्णिरङ्गुष्ठाग्रेण संस्थितिः वामश्चैव स्वभावस्तः सूचीपादः प्रकीर्तितः नृत्तेनोपुरकरणे प्रयोगस्तस्य कीर्तितः पादजङ्घोरुकरणं समं कार्यं प्रयोक्तृभिः
पादस्य करुणे सर्वं जङ्घोरुकृतमिष्यते यथा पादः प्रवर्तेत तथैवोरुः प्रवर्तते तयोः समानकरणात् पादचारीं प्रयोजयेत्। इत्येतदङ्गजं प्रोक्तं लक्षणं कर्म चैव हि अतः परं प्रवक्ष्यामि चारीव्यायामलक्षणम् इति भारतीये नाट्यशास्त्रे अङ्गाभिनयः नाम 9मो अध्यायः समाप्तः। धन्यवादः।